अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दिल्ल्यां निर्वाचनप्रचारक्रमः तीव्रीभूतः। भाजपादलाय योगी आदित्यनाथः कुर्यात् जनसभात्रयम्। राहुलगान्धेः मुस्तफाबाद इत्यत्र प्रचारयात्रा भवेत् अद्य। महाराष्ट्रस्य जलगांव इत्यत्र रेलयानदुर्घटनायां 12 जनानां मृत्युः। दुर्घटनायाः अन्वीक्षणं करिष्यति रेलसुरक्षायुक्तः। डोनाल्ड ट्रम्प इत्यसौ प्रकाशितवान् मेक्सिको सम्बद्धसीमायाम् इतोपि सार्धैकसहस्रं सैनिकानां प्रेषणपरमादेशम्। संयुक्तराज्य अमेरिकादेशे अवैधप्रवेशः भवेत् सर्वथा निषिद्धः। भारत इंग्लैंड दलयोः मध्ये ह्यः प्रभृति क्रिकेट क्रीडायाः 20-20 स्वरूपान्वितायाः पञ्चस्पर्धा संयुतशृङ्खलायाः प्रथमस्पर्धायां भारतेन इंग्लैंड दलं 7 रक्षापुरस्सरं पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सम्पन्ने केन्द्रीयमन्त्रिमण्डलस्य समुपवेशने अनेके महत्त्वपूर्णाः निर्णयाः ख्यापिताः। मन्त्रिमण्डलेन जूट इत्येतस्य न्यूनतमसमर्थनमूल्ये किं वा प्रति क्विण्टल् परिमाणे सपाद 300 रूप्यकाणां वर्धनाय निर्णयः कृतः अस्ति। एवं जूट इत्यस्य न्यूनतमसमर्थनमूल्यं व्ययात् प्रतिशतं 67 अधिकं निर्धारितमस्ति। ऐषमः सत्रार्थं जूट इत्यस्य न्यूनतमसमर्थनमूल्यं प्रति क्विण्टल् मितं 50-650 रूप्यकाणि निर्धारितानि सन्ति। इस वर्ष 2025-26 के सीजन के लिए रॉ जूट की एमएसपी इसी आधार पर लगभग 6% बढ़ाई गई है। अब वो 5,650 रुपये प्रति क्विंटल रहेगी, जो लागत मूल्य से लगभग 67% ज्यादा है। तो 5,650 प्रति क्विंटल एमएसपी रॉ जूट पर लागत से 67% अधिक, पिछले साल की तुलना में 315 रुपये बढ़त, जो 6% बनती है। केन्द्रीय मंत्रिमण्डलेन राष्ट्रीय स्वास्थ्याभियानं 5 वर्षावध्यर्थं वर्धितमस्ति। एतेन सहैव राष्ट्रीय स्वास्थ्याभियानस्य अन्तर्गतोपलब्धीनाम् अनुगुणं सम्बद्धं महत्त्वपूर्णम् अनुमोदनमपि केन्द्रीय मंत्रिमण्डलेन कृतमस्ति। नेशनल हेल्थ मिशन को आगे भी चालू रखने का, 5 साल के लिए नेशनल हेल्थ मिशन को आगे कंटिन्यू करने का आज अहम फैसला कैबिनेट ने लिया है। नेशनल हेल्थ मिशन के द्वारा जिस प्रकार के ऐतिहासिक टारगेट्स को मीट करने का काम गत 10 वर्षों में माननीय प्रधानमंत्री जी के नेतृत्व में हुआ है। प्रधानमंत्री अथ भाजपा इत्येतस्य दलस्य वरिष्ठ नेता नरेन्द्र मोदी ह्यः दिल्ली विधानसभा निर्वाचन प्रचाराभियानान्तर्गतं भाजपा इत्येतस्य दलस्य निर्वाचनप्रकोष्ठस्तरीय कार्यकर्तृभिः सह नमो ऐप् इत्येतस्य दूरभाषानुप्रयोगमाध्यमेन संवादं साधितवान्। एतस्मिन् कार्यक्रमे भाजपादलीयाः कार्यकर्तारः स्वस्वनिर्वाचनप्रकोष्ठानां दृढनाय सन्दिष्टाः। अपरत्र महाकुंभस्थले प्रयागराजे ह्यः योगी प्रशासनस्य मन्त्रिमण्डलस्य अपि महत्त्वपूर्णं समुपवेशनमासीत्, यत्र अनेके महत्त्वपूर्णाः निर्णयाः स्वीकृताः। मुख्यमंत्री योगी आदित्यनाथः उक्तवान् यत् सर्वे मन्त्रिणः अत्र प्रयागराजे महत्त्वपूर्णविषयेषु चर्चां कृतवन्तः। तेन सूचितं यत् महाकुंभक्षेत्रस्य विस्तारः राज्यस्य राजधानीं लखनऊ क्षेत्रम् इव प्रयागराजं समेत्य चित्रकूटं, वाराणसीं, विन्ध्याचलं यावत् आधारभूतसंरचनायाः विकासेन समं करिष्यते। अत्रैव गंगा द्रुतमार्गस्य अपि विस्तारः भविष्यति।
द्रुतमार्गः च एषः पूर्वाञ्चलद्रुतमार्गेण सह सम्बद्धः भविष्यति। प्रयागराज के लिए एक सुपर स्पेशलिटी हॉस्पिटल के लिए एक बॉन्ड जारी करने जा रहा है। प्रयागराज के साथ साथ इस पूरे क्षेत्र का एक सस्टेनेबल डेवलपमेंट के कार्यक्रम के साथ जोड़ने की कार्रवाई आदरणीय प्रधानमंत्री जी की प्रेरणा से इसको आगे बढ़ाने के लिए सरकार ने तय किया है। लखनऊ में हम लोगों ने स्टेट कैपिटल रीजन लखनऊ और उसके आसपास के जनपदों को मिलाकर के एक डेवलपमेंट का प्लान बनाया है। ऐसे ही प्रयागराज और चित्रकूट को मिलाकर के एक डेवलपमेंट रीजन यहां पे हम डेवलप करेंगे। इसके लिए इंफ्रास्ट्रक्चर के लिए जो महत्वपूर्ण होगा वह एक गंगा एक्सप्रेसवे का एक्सटेंशन हम लोग देंगे। मुख्यमंत्री योगी आदित्यनाथः तत्रैव उक्तवान् यत् मन्त्रिमण्डलेन बलरामपुरे पूर्वप्रधानमन्त्रिणः कीर्तिशेषस्य अटलबिहारी वाजपेयीवर्यस्य नाम्ना चिकित्सामहाविद्यालयस्य स्थापनायाः अपि निर्णयः कृतः अस्ति इति। मन्त्रिमण्डलीय समुपवेशनात् पश्चात् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः स्वमन्त्रिमण्डलसहयोगिभिः सह त्रिवेणीसङ्गमे पुण्यावगाहनं कृतवान्। तावत् महाकुम्भकाले उत्तरप्रदेशस्य मन्त्रिमण्डलवर्तिमन्त्रिभिः सम्पाद्यमाने गङ्गास्नानसमये सामान्यभक्तेभ्यः असौविध्यं न स्यात् तदर्थं तत्र सर्वतः अवधानं समुपकल्पितम्। दिल्ली विधानसभा निर्वाचन संगरे कांग्रेस दलेन आम आदमी पार्टी इति दलमालक्ष्य नूतनः एकः भ्रष्टाचारपरः आरोपः ख्यापितः। वरिष्ठः कांग्रेस नेता अजय माकन इत्यसौ दिल्ल्याः पूर्वमुख्यमन्त्रिणि अरविन्द केजरीवाले 82,300 कोटिरूप्यकाणां स्वास्थ्यसम्बद्धप्रवञ्चनायाः आरोपं प्रकाशितवान्। असौ उक्तवान् यत् केजरीवालस्य दिल्ली प्रशासने कृताः आरोपाः गभीराः सन्ति। अथ केजरीवालेन एतस्मिन् विषये उत्तरं दातव्यम्। इस वक्त 14 सीएजी की रिपोर्ट्स, 14, एक नहीं, दो नहीं, 14 सीएजी की रिपोर्ट, इतनी भयानक रिपोर्ट है एक से एक, जिसमें भ्रष्टाचार के गंभीर आरोप केजरीवाल सरकार के ऊपर लगाए गए। ये भ्रष्टाचार के से भरे हुए पन्ने, जिसको एक ऐसे ही एक पन्ने को 14 में से एक जो कि हेल्थ के मुतालिक है, जिसके अंदर मैंने ये देखा और पाया 382 करोड़ रुपए का घोटाला केजरीवाल के ऊपर सीधे सीधे इसके अंदर है। महाराष्ट्रस्य जलगांव इत्यत्र पुष्पक एक्सप्रेस इत्यस्य रेलयानस्य कतिपययात्रिणः विपरीतदिशा आगच्छता कर्णाटक एक्सप्रेस इति रेलयानेन दुर्घटनाग्रस्ताः जाताः। एतस्यां हि दुर्घटनायां 12 यात्रिणां मृत्युः अभवत्। तत्रैव केचन व्रणिताः अपि संसूच्यन्ते। चेन पुलिंग इति आकस्मिकावरोधकेन एषा दुर्घटना आपन्ना। जलगांव इत्यस्य परांडा स्थानकात् अनतिदूरमेव एषा दुर्घटना अभवत्। महाराष्ट्रस्य मुख्यमंत्री देवेन्द्र फडणवीसः एतस्मिन् क्रमे मृतकानां परिवारेभ्यः 5 लाख रूप्यकाणाम् आर्थिकसहायता प्रदानाय अथ व्रणितानां चिकित्साव्ययवहनाय अपि सूचितवान्। तत्रैव रेलमन्त्री अश्विनी वैष्णवः घटनामालक्ष्य दुःखम् अभिव्यक्तवान् अथ दुर्घटनायाः अन्वीक्षणार्थम् अधिकारिणः निर्दिष्टवान्। केरलराज्यस्य मावेलिककारा इत्यत्र विद्याधिराजविद्यापीठं सैनिकस्कूल इत्याख्यस्य प्रथमसत्रस्य उद्घाटनकार्यक्रमे रक्षामन्त्री राजनाथसिंहः सहभागमकरोत्। कार्यक्रमं सम्बोधयन् तावत् रक्षामन्त्री उक्तवान् यदेषः विद्यालयः विद्याराजाय श्रद्धाञ्जलिरूपः अस्ति। असौ संसूचितवान् यत् एतस्मिन् विद्यालये समाजस्य प्रत्येकं वर्गेभ्यः छात्राः शिक्षायै अवसरं प्राप्स्यन्ति। रक्षामन्त्री उक्तवान् यत् एषः विद्यालयः कन्याभ्यः अपि समानावसरान् उपलब्धान् कारयेत् इति। I am certain that this Sainik school will help in providing a kind of education, skill and values which would ensure the transformation of children in the right mold. This will be great tribute to the Vidyadhiraj Chakambiji
as the new Sainik School will not only provide opportunity of quality education to all sections of the society, but will also provide equal opportunity to girls. We would thus be able to achieve our vision of presenting Bharat with a strong, patriotic, proud and disciplined young citizens who would be an asset for our nation. कन्यां रक्षय कन्यां पाठय इत्यभियानस्य 10 वर्षाणि पूर्णतां गतानि। एतदवलम्ब्य दिल्लीस्थिते विज्ञानभवने आयोजिते एकस्मिन् कार्यक्रमे केन्द्रीयमन्त्री जेपी नड्डा सम्बोधनं कृतवान्। असौ तत्र उक्तवान् यत् 14,200तमवर्षस्य अनन्तरं स्थितिः भद्रतरा जायमाना अस्ति इति। गणतन्त्रदिवसस्य आयोजनक्रमे दिल्ल्यां सुरक्षाव्यवस्थाः अभिवृद्धाः सन्ति। राजधान्यां दिल्ल्यां जनवरी मासस्य 26 दिनाङ्के आयोक्ष्यमाणाय कार्यक्रमाय सहस्रशः सैनिकानां नियोजनं कृतमस्ति। सुरक्षादृशा कर्तव्यपथस्य इंडिया गेट इत्यस्य च समीपे सुरक्षा सञ्चेतना अस्ति प्रकाशिता। अथ दिल्ली समीपवर्ति क्षेत्रेषु अपि सुरक्षा सुदृढ़ा कृता अस्ति। गणतन्त्रदिवसावसरे कनॉट प्लेस इत्येतदर्थं गमनागमनमार्गेषु अपि सुरक्षायाः निरीक्षणपरा सुदृढ़ा व्यवस्था अस्ति। भूमेः आरभ्य आकाशं यावत् सुरक्षा व्यवस्था उत्कृष्टा कल्पिता अस्ति। ड्रोन इति नभोयन्त्रैः अपि सुरक्षा क्रियमाणा अस्ति। अवधेयं यत् अद्य जनवरी मासस्य 23 दिनाङ्के सञ्चलनपूर्वाभ्यासः जायमानः अस्ति। संयुक्तराज्यामेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः शपथग्रहणात् परमेव प्रायः 80 संख्याकैः महत्त्वपूर्णविषयैः सम्बद्धेषु आरम्भिकादेशेषु हस्ताक्षरं कृतवान्। असौ WHO अर्थात् विश्वस्वास्थ्यसङ्घटनम् इत्यस्मात् संयुक्तराज्यामेरिकादेशस्य बहिः स्थापनपरे आदेशे हस्ताक्षरं कृतवानेव। अपरत्र एतेषु महत्त्वपूर्णनिर्णयेषु एव एकतमां जन्मसिद्धनागरिकतामपि संयुक्तराज्यामेरिकादेशे ट्रम्प इत्यसौ समाप्तवान्। तेन स्वीयादेशमेतम् अतीव महत्त्वपूर्णं वर्णयित्वा वर्षदर्शकेभ्यः एतस्य कृत्यस्य कार्यान्वयनं प्रतीक्ष्यमाणम् आसीत् इत्यपि प्रतिपादितम्। आदेशस्य एतस्य कारणात् साम्प्रतं संयुक्तराज्यामेरिकादेशे अवैधरूपेण प्रविष्टेभ्यः अथ तदीयबालेभ्यः सामाजिकसुरक्षापत्राणि, पारगमनपत्रादीनि किंवा अन्यानि नागरिकतासम्बद्धानि पत्रादीनि न निर्मास्यन्ते इति। अपरत्र डोनाल्ड ट्रम्प इत्यसौ मेक्सिको सम्बद्धसीमायाम् इतोपि सार्धैकसहस्र सैनिकानां प्रेषणपरमादेशमपि प्रकाशितवान्। एतेन मेक्सिकोदेशतः अवैधरूपेण आगम्यमानानां जनानां संयुक्तराज्यामेरिकादेशे प्रवेशः सर्वथा निषिद्धः भवेत्। भारत इंग्लैंड दलयोः मध्ये ह्यः प्रभृति क्रिकेट क्रीडायाः 20-20 स्वरूपान्वितायाः पञ्चस्पर्धा संयुतशृङ्खलायाः प्रथमस्पर्धायां भारतेन इंग्लैंड दलं 7 ओभरक्षापुरस्सरं पराजितम्। इंग्लैंड दलेन पूर्वं क्रीडता केवलाः 32 धावनाङ्काः एव अर्जिताः। भारतस्य कन्दुकक्षेपकाणां सर्वेषां भद्रतरप्रदर्शनकारणात् इंग्लैंड दलीयाः वेल्लकाः अधिकधावनाङ्कानाम् अर्जने असफलाः सिद्धाः। तावत् 33 धावनाङ्कानां लक्ष्यावाप्तिक्रमे अभिषेक शर्मणः तीव्रतरैकोनशीति धावनाङ्कानां कारणात् भारतेन 13 कन्दुकक्षेपचक्रेषु एव प्रभुत्वपूर्णः विजयः स्वायत्तीकृतः इति। एतद्धि वार्तासंस्करणमधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।